उदयनं गोपा अलिसन्नलिसन्नुदाहाञ्जा सदिशो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अतोजेयस्य सन्वानो हन्तेभ्यो करन् नमः परमुञ्च धन्मन समयो राज्यो जामो जासते हस्ते कवः भगवो भवाभिषन्दनो कपदिनो विशल्यो वानवान् उदय अने सन्नसजाय कवापुरसरिखङ्गति राते निर्मेषुसमासे बभूवते धनो दयास्मान् विशलसमयमयां परिते धन्मनो हेन्द्रस्मामृतब्दु विश्वतः अतो जयकुलिसमार्यस्मन्निधे धम्म सहस्राङ्कसते कुदे निशिल्यसल्यानां मुखाशिवो नः सुमना भवा नमस् आयुधाय नाथताय विष्णवे भाभ्यां वदते नमो बाहुभ्यां तव धन्मने मानो महन्तमुत मानो अर्वकं मानो चण्डमुत मानो चिदं मानो वदे पितरं मोत मातरं मानः प्रियास्तनवो रुद्रवीकः मानस्तोके तनये मानः आयुकि मानो गोकु मानो अश्वे कुरेरिकः मानो वीरारुद्भामिनो वदीररुन्धः सदमित्वा हवामहे नमः संभवाय तमयो भवाय नमः शङ्कराय च महे नमो नमः भवे भवे नानि भवे भवसे मां वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पिकनाय नमो बलविघ्नाय नमो बलाय नमो सर्वभूतमनाय नमो मनोमनाय नमः घोरेभ्यो घोरेभ्यो घोरघोन्तरेभ्यः सर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्।